अस्य श्री शुक्रकवचस्य मन्त्रस्य भारद्वाज ऋषिः अनुष्टुप् छन्दः शुक्रो देवता शुक्रप्रीत्यर्थं जपे विनियोगः मृणालकुन्देन्दुयोजसुप्रभं पीताम्बरं प्रसतुमक्षमालिनं समस्तशास्त्रार्थनिधिमहातं ध्यायेत् कविवाञ्छार्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरो पातु श्रोतं मे चन्दनं युतिः पातु मे नासिकां काव्यो वन्दनं दैत्यवन्दितः जिह्वा मे चोषणा पातु कंठं श्रीकण्ठभक्तिमान् भुजो तेजो निधिः पातु कुक्षि पातु मनोव्रज नाभिभृक्सुतं पातु मध्यं पातु महीप्रिय कटी मे पातु विश्वात्मा उरु मे सुरपूजितः जानो जाङ्गयः हरः पातु जङ्गे ज्ञानवतां वरः गुल्फो गुणनिधिः पातु पातु पादो वराम्बरः सर्वाङ्गानि मे पातु स्वर्णमालेन परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः।